भोजनानन्तरं गहनं चिन्तनं कर्तुं कश्चन क्लेशः भवति अस्माकं कृते। अतः वयं लघु लघु वाक्यानि अस्माकं यानि वाक्यानि सन्ति अस्माभिः लिखितानि वा अथवा तत् समानरूपाणि वाक्यानि स्वीकृत्य परस्परं विचारं कुर्मः। अस्तु, प्रारभामहे। आम्, ओम यदविद्याविलासेन भूतभौतिकसृष्टयः तं नौमि परमात्मानं सच्चिदानन्दविग्रहम्। वयं दिनत्रयं यावत् व्याकरणसम्बद्धविषयाः एवमेव तत्र व्याकरणे प्रत्ययाः कारकविभक्ति संबद्धाः नैकान् विषयान् ज्ञातवन्तः। अतः इदानीं किञ्चित् धैर्यम् आगतं स्यात्। इदानीं तत्र कथं प्रयोगाः भवन्ति प्रत्ययानाम् उपयोगे सति एतत् सर्वं वयं प्रायः लिखितवन्तः। अतः इदानीं काञ्चन वाक्यानि मया किञ्चित् संस्कृत्य तत्र लिखितं। तत् एव अन्तिमं रूपमिति नास्ति। अहम् एकवारं विचिन्त्य तथा लिखितवान्। ततः अपि इतोपि सुन्दरतया इतोपि परिनिष्ठितं रूपं समानेतुं वयं समर्थाः। अस्तु, पश्यामः। कश्चित् उत्थाय नाम मा पठतु, इदं वाक्यं स्वयं पठन्तु भवन्तः। अत्र दोषाः सन्ति वा न वा? अद्यत्वे यासां बालकथानाम् अस्माकं प्रत्येकस्मिन् गृहे प्रचलिताः सन्ति ताः सर्वासां मूलस्रोतः सर्वमान्यरूपेण बौद्धिकताः एव सन्ति। शुद्धः वा? कैसे होगा? लिखनी है, कैसे होगा? नुदन सबसे नीचे आरेखम नहीं क्या है क्या हाँ स्लाइड है पीडीएफ पर क्या साइंस क्या स्टार्ट करो तो इसमें बता पीपीटी आसी इधर पीपीटी आसी तत् पीडीएफ कलर तस्य पीडीएफ किन्तु अत्र अस्तु, कुत्र कः एक उत्थाय कोऽपि वदतु कुत्र दोषः अस्ति? यासां बालकथानाम् अस्माकं प्रत्येकस्मिन् गृहे प्रचलिताः सन्ति ताः सर्वासां मूलस्रोतः। याः बालकथाः अस्माकं प्रत्येकस्मिन् गृहे प्रचलिताः सन्ति ताः सर्वाः एवं वा? वाक्यस्य शुद्धं रूपं लिखन्तु स्वकापिकायां शुद्धं लिखन्तु अग्रे अहं दर्शयिष्यामि। तत्रापि यदि भवन्तः किञ्चित् परिष्कर्तुम् इच्छन्ति
भवतां लेखनानुसारं वक्तुं प्रभवन्ति। इदानीम् एतस्य उचितं रूपं यत् मम मनसि समागतं तदहं लिखितवान्। तस्यापि वाक्यस्य दर्शनं वयं कुर्मः। तेन सह भवतां यदि उत्कृष्टता अस्ति तदपि भवन्तः वक्तुं प्रभवन्ति। अस्माकं कृते यानि पत्राणि प्राप्तानि अथवा यानि पत्राणि लब्धानि ततः एव इदं वाक्यम्। साक्षात् इदं वाक्यं लेखनीयमिति नास्ति, तद्दृष्ट्वा भवन्तः समीकृत्य भवतां टिप्पण्यां लेखितुं प्रभवन्ति। जातम्? सर्वे लिखितवन्तः वा? अस्तु। इदानीं कश्चित् सर्वे लिखितवन्तः स्युः? मानव निर्दिशतु वयम् इति सर्वे तथा सन्नद्धाः भवेयुः, अन्यथा वृद्धाः वदन्ति अन्ये तु सुखेन। इदानीं गणाः निर्मिताः, तत्र प्रथमगणे ये केऽपि सन्ति हस्तम् उत्थापयन्तु। प्रथमगणः केषाम् अस्ति? ओ भूपाल् वर्श्रिया भवत्सु सा वदति, प्रियङ्का इति खलु? सा अन्ते उपविष्टवती। भवती किं लिखितवती? श्रावयतु। नाम इदम् एतत् वाक्यं यदस्ति तत् भवती शुद्धं कृतवती वा? न कृतवती? तर्हि करोतु। वस्तु एषा आसीत्, करोतु। समस्या सर्वे इदानीं सर्वेपि वदन्तः आसन् सर्वे लिखन्तु किम् अशुद्धमिति। कक्षायां सन्ति काले अपने अन्यः इदानीं ये उत्थिताः, भवान् वदतु। अद्यत्वे याः बालकः पठतु, यद् लिखितं पठतु, तदेव लिखितं यत् तदेव दृष्ट्वा पठतु। अद्यत्वे याः बालकथाः अस्माकं उत्तमं, तदेव पठतु। याः बालकथाः अस्माकं प्रत्येकस्मिन् गृहे प्रचलिताः सन्ति तासां सर्वासां मूलस्रोतांसि सर्वमान्यरूपेण बौद्धकथा एव सन्ति। बौद्धकथा मूलस्रोतांसि किम् उक्तम्? मूलस्रोतांसि सर्वमान्यरूपेण बौद्धकथा एव सन्ति। तत्र एकवचनेनापि भवितुमर्हति, मूलस्रोतः इत्यपि भवति। सम्यक्। दोषान् गणयतु, भवान् तिष्ठतु, उपविशतु। के दोषाः तद् वदतु। कुत्र कुत्र दोषः वर्तते? अत्र किं भवितव्यं? बालकथाः। अस्तु, कुत्र? अधुना मेलनीयं न केवलं दोषाः। रूपं कथं चलति स्रोतशब्दस्य? स्रोतः, स्रोतांसि, स्रोतः, स्रोतसि, स्रोतांसि। किञ्चित् जागरूकैः भाव्यं। मनः, तस्यापि क्रमः। मनसि, मनसांसि, तद्वत् रूपं चलति। अवगतं वा? अन्यः कोऽपि वदति? भवद्भिः यद् लिखितं, भवन्तः यद् लिखितवन्तः टिप्पण्यां तदेव श्रावयन्तु। राहुल वदतु। अद्यत्वे याः बालकथाः अस्माकं प्रत्येकस्मिन् गृहे प्रचलिताः सन्ति तासां सर्वासां मूलस्रोतः सर्वमान्यरूपेण मूलस्रोतः सर्वमान्यरूपेण बौद्धकथाः एव। कथाः इत्यत्र कथाः इत्यत्र वचनं किम्? स्रोत इत्यत्र भवान् किम् अलिखत्? स्रोत
सत्यं किं वचनं साम्यता जायते किं न श्रोतः इति शक्यते भवन्ति श्रोतांसि न तेषां श्रोतः इत्यपि भवितुमर्हति कोऽपि क्लेशः नास्ति। समस्या का तद्वदतु किं भवान् तत्र सन्ति श्लोकम् अस्ति अस्ति स्यात् अस्ति स्यात् न एवं तेषां स्रोतः तासां स्रोतः सर्वमान्यरूपेण बौद्धिकता एव सन्ति। नाम स्रोतः इति शब्दस्य का अर्थः आधारः इति तदानीं भवितुमर्हन्ति कथाः एवं खलु श्रोतांसि भवन्ति इत्येव नापेक्षते एवं सन्ति इत्येव श्रोतांसि इति तत्र भवति तदानीमेव सन्ति इति भवेत् इति नास्ति आधारः मूलम् इत्यर्थः। अस्तु मया किं लिखितं पश्यन्तु किमपि दोषः अस्ति वा प्रत्येक अस्माकम् इति गृहेषु प्रत्येकम् इति शब्दः मया न लिखितः अद्यत्वे याः बालकथाः अस्माकं गृहेषु प्रचलिताः सन्ति तासां सर्वासां मूलस्रोतः बौद्धिकताः एवेति सर्वसम्मतम् अस्ति अथवा सर्वसम्मतः विषयः अस्ति इत्यपि शक्यते। यथा वयं किञ्चित् संक्षिप्ततया लिखितुं शक्नुमः तदर्थं प्रयत्नः कर्तव्यः। इदानीम् इदमेव अन्तिमं रूपम् इति नास्ति मदपेक्षया भवन्तः इतोपि उत्तमतया लेखितुं प्रभवन्ति तत्र कोऽपि संशयः नास्ति। अवगतं वा? अस्तु अग्रे गच्छामः। लिखन्तु तस्य तत्र दोषाः सन्ति खलु सन्ति वा न वा इति पठन्तु। प्लेटो महोदयः क्रेटिलस् इत्यस्मिन् नाम सः ग्रन्थः वा इति मया नावगतः मूलमपि अहं दृष्टवान् यतो दीर्घवाक्यानि सन्ति तस्य आरम्भः कुत्रचित् अस्ति परन्तु अहं झटिति वाक्यं स्वीकर्तव्यम् इति कृत्वा प्लेटो महोदयः क्रेटिलस् इत्यस्मिन् एकां कथां दत्तवान् यस्याम् एकः गर्दभः सिंहस्य त्वकं धरित्वा सर्वान् भयभीतं करोति। शुद्धं वा? किं धृत्वा तत् भवान् लिखतु। इदानीं कृपया लिखन्तु असेव परिष्कृत्य भवन्तः भवतां टिप्पण्यां लिखन्तु। एतस्यैव परिष्करणं सम्पाद्य भवन्तः भवतां टिप्पण्यां कृपया लिखन्तु। प्लेटो महोदय क्रेटिलस इति इस क्रेटिलस ग्रंथ में एका कथा दिया है ऐसे है मूल में कथा दिया है जिसमें गर्दभ सिंह के त्वक का धारण करके सबको भयभीत कर रहा है। ये हिंदी में वाक्य है। एतावता यः नोक्तवान् सः कश्चित् उत्थाय स्वकीयं वाक्यं श्रावयतु। भीति मास्तु तत्र सः तु अस्तु भवान् तु वदति एव अस्तु वदतु। तत्रापि उचितशब्दाः कुत्र प्रयोक्तव्याः हिंदी भाषायां कथमपि चलति परन्तु दत्तवान् इति शब्दं स्वीकृत्य वयं सर्वत्र तमेव शब्दं प्रयुञ्ज्महे इति किञ्चित् दानार्थम् अन्येपि शब्दाः ग्रन्थे किमपि स्थापयतु तत्र कोऽपि दोषः नास्ति।
महोदयः क्रिटिकल इत्यस्मिन् पुस्तके हम्म एकां कथां बध्नात् बध्नात् हाँ यस्याम् एकः गन्धर्वः हम्म तस्य त्वचं कृत्वा सर्वान् त्वचमिति भवति वा द्वितीय एकवचने त्वकम् इत्यस्य तत्तु दोषः खलु भवतः परिष्कारः कर्तव्यः त्वक् शब्दः कथं भवति त्वक् त्वचौ त्वचः पुनः त्वक् त्वचौ त्वचः इत्येव खलु त्वक् एव भवति सम्यक् सर्वान् स्त्रीलिङ्गान् स्त्रीलिङ्गे त्वचं त्वचम् इति स्यात् वा त्वक् त्वचौ त्वचः इत्येव पश्यन्तु एकवारं हा? किमस्ति त्वचम् इत्युक्ते त्वचम् इति अस्ति ओहो स्त्रीलिङ्गे केवलं स्त्रीलिङ्गे एव अस्ति वा त्वक् शब्दः अन्यं किमपि तादृशं सदृशं शब्दं वदन्तु त्वक् शब्द इव चर्म इति नास्ति अर्थः अहम् अर्थं न पृष्टवान् सम एव अस्ति वा अतः एव त्वचा इति चिह्नितमस्ति ओके अस्तु अस्तु तर्हि त्वच त्वक् एवं भवितुमर्हति त्वचं त्वचं कृत्वा सर्वान् भयभीतान् करोति अस्तु अन्यः कोऽपि लिखितवान् वा सर्वे लिखितवन्तः भवान् प्लेटो महोदयः क्रेटिलस् इत्यस्मिन् एकां कथां दत्तवान् यस्याम् एकः गर्दभः सिंहस्य त्वचं वा रूपं धृत्वा सर्वेषु भीतिं जनयति सर्वेषु भीतिं जनयति सम्यक् सर्वे पश्यतु एवं सर्वेषु भीतिं जनयति इति साधुप्रयोगः एवं सर्वान् भाययति तदेव रूपान्तरणं कृत्वा कथं लिखितुं शक्नुमः इति सः स्वकीयम् उक्तवान् दत्तवान् इति तदेव समीचीनं तथा समीचीनं नास्ति वयं किं कुर्मः भारतीयभाषा अन्याः यथा सन्ति तथैव तत्रस्थान् शब्दान् एव आदौ गृह्णीमः परन्तु अस्माकं रुचिः यदा न भवति वारं वारं तत् श्रुत्वा पुनः परिवर्तयामः अतः प्रथमवारे लेखने दत्तवान् इति आगच्छति यतोहि मूले तदेव अस्ति इति कृत्वा परन्तु द्वितीयवारं स्वकीयं वाक्यं स्वेन निर्मितं वाक्यं यदि पठामः तदानीं किञ्चित् ददाति इत्यपि दत्तवान् इति तथैव भवति अस्तु प्लेटो महोदयः क्रेटिलस् इत्यस्मिन् एकां कथाम् अलिखत् मया एवं चिन्तितं दत्तवान् इति समीचीनं नास्ति इति कृत्वा दत्तवान् प्रदर्शितवान् यस्याम् एकः गर्दभः सिंहस्य त्वचा स्वम् आच्छाद्य सर्वान् भयभीतान् करोति शक्यते वा इतोपि परिष्कारं कर्तुं परिष्कारः सर्वदा भवितुमर्हति अत्र पश्यन्तु एतत्रैव अवधानं देयं सर्वान् इति बहुवचनान्तम् अत्र आगत्य भयभीतम् इति जातं भयभीतान् इति भवेत् खलु सर्वेषां तत्र विशेषणं भवति भयभीताः ते कीदृशाः आसन् भयभीताः आसन् तर्हि तेषां विशेषणत्वेन तद् भवेत् अस्तु अग्रे सरामः किमपि न वदन्ति गच्छामः लिखन्तु लिखन्तु तस्य परिष्कारं कृत्वा लिखन्तु स्वयं यथा इदानीं तत् पेजेस् यानि पुटानि
स्वीकृतवन्तः तत् दृष्ट्वा यथा वयं परिष्कारं कुर्वन्तः स्मः तद्वदेव लिखन्तु तत्र परिष्कारं कृत्वा स्वकीय टिप्पण्यां लिखन्तु पुनर्मोषिको भव इति कथां जानन्ति खलु प्रायः सा एव कथा इति मम भाति कः वदति अस्य परिष्कृतं रूपं सम्पूर्णवाक्यस्य निर्मितवाञ्च इति भिन्नं वाक्यं कुत्र तं सर्वाङ्गसुन्दरीं युवतीं निर्मितवाञ्च हा तद् भिन्नं वाक्यम् एतद् एवं। करणीयं वाक्यं तु शुद्धं प्राक् किमपि वर्तते अनन्तरं किमपि भविष्यति मध्ये यदस्ति तद् दत्तम् अधुना एतत् संशोधयति अत्र पश्यन्तु सर्वाधिकशक्तिशाली पतिः प्राप्त्यर्थं लिखन्तु वो केवलं वाचा लिखन्तु एकवारं प्राप्त्यर्थम् इत्युक्ते परिष्कृतं रूपं लिखन्तु लिखन्ति वा सर्वे न परिष्कृत्य लिखन्तु दोषः भवति चेत् चिन्ता नास्ति अनन्तरं भवन्तः स्वयमपि परस्परं प्रदर्श्य परिष्कर्तुं शक्नुवन्ति वाक्यार्थबोधः जायेत तथा वाक्यं निर्मान्तु येन भवति वस्तुतः यः ग्रन्थः प्राप्तः सः अतीव हाँ कः वदति कथयन्तु भोः सर्वेषाम् अवसरः समागच्छति तथा उत्थापयति तर्हि एकैकः क्रमशः वदन्तु ये तथा वक्तुं वाञ्छन्ति ते आदौ प्रयासं भविष्यति न कुर्वन्ति चेत् न भविष्यति किं जातम् आगमिष्यति वा एवं वा एटीएम् अस्ति स्वपिति दर्शनम् ओहो सः वदतां देवराज महोदय हाँ कः श्रावयति कृपया यहाँ पर क्या है उसको सर्वांग सुंदरी युवती बना दिया वह जो है सर्वाधिक शक्तिशाली पति को प्राप्त करने की इच्छा से अभिभूत होकर वह एक मूषक को ही सबसे शक्तिशाली अधिक सर्वाधिक सशक्त मतलब सर्वाधिक शक्तिशाली समझकर ऐसे मानकर उनसे विवाह करने के लिए इच्छा प्रकटित की उसके बाद वह देवी विवश होकर उसको फिर से मूषक बना दिया क्या वदते सर्वेभ्यः एकवारं वसन्तु सर्वे अवसरशालिनः भगवान पृष्ठवान् खलु मम गणे भवान्
अस्तु भवान् वदतु किं लिखितवान् वदतु भवान् अस्तु वयं यः यत्नं करोति यः वदतु भवान् वदतु तां सर्वाङ्गसुन्दरीं युवतीं निर्मितवान् च सर्वाधिकशक्तिशालिनं पतिं प्राप्त्यर्थम् अभिभूतः स एकं मूषकमेव सर्वाधिकं सशक्तं मत्वा तेन सह विवाहं कारयितुम् इच्छति च विवशो भूत्वा तां देवीं पुनः मूषिकां निर्मितवान् भूत्वा देवी ताम देवी ना वह देवी उनको बना दिया मूषक देवी को नहीं बनाया देवी ने उसको मूषक बना दिया ऋषि ने देवी को पुनः मूषिका बना दिया ना ऐसा नहीं है ऋषि का नहीं है वो कहानी अलग है हाँ वो सावधत वदत यह देवी है देवी सब कर रही है हाँ उस वाक्य को समझना बहुत हाँ हाँ शक्तिशाली प्राप्त्यर्थम पतिः प्राप्त्यर्थम एवं भवति वा तत् पतिः प्राप्त्यर्थम भवति वा हाँ पति प्राप्त्यर्थम नो चेत् पत्युः प्राप्त्यर्थम कामनायाम् अभिभूतः सः काम एकः हाँ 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 सः एकः मूषकः एव सर्वाधिकः सशक्तः प्राप्य तेन विवाहं कर्तुम् इच्छा न सः मूषकः सर्वाधिका हाँ प्राप्यति वा तत्र कथं द्वितीय आगच्छेत् हाँ हाँ तम मूषकं सर्वाधिकं सशक्तं प्राप्य तेन विवाहं कर्तुम् हम्म। इच्छा प्रकटयति इच्छा तद् हाँ इच्छां प्रकटयति शुद्धं सम्यक् हाँ देवी तं पुनः मूषकं कृतवती सम्यक् सम्यक् अस्तु एवं प्रयत्नः कर्तव्यः दोषाः भवन्ति मम वाक्येपि दोषाः स्युः संकोचश्चेत् क्लेशः इदानीं तदेव वक्तुं पश्यन्तु मदीयं रूपमिदं तत्रापि परिष्कर्तुं शक्नुवन्ति यतोहि क्वचित् तत्र क्लेशः भवति तदानीं लङ् लकारस्य प्रयोगः अपेक्षितः भवति प्राथमिकस्तरे द्वितीयस्तरे तु कर्तुं शक्नुमः तर्हि तं गर्दभं सर्वाङ्गसुन्दरीत्वेन पर्यनमयत् अथवा निरमात् इत्यस्ति खलु लङ् लकारे एकवचनं तथा सर्वाधिकशक्तिशालिनः पत्युः प्राप्तिकामनया अभिभूता सा एकं मूषकमेव सर्वाधिकशक्तिसम्पन्नमिति मत्वा तेन मूषकेन सह विवाहं कर्तुम् ऐच्छत् विवशतया सा देवी तं पुनः मूषिकात्वेन पर्यनमयत् चिन्ता नास्ति वा परिष्कर्तुं प्रभवन्ति इतोपि सरलतां सम्पादयितुं शक्नुवन्ति भवन्तः तत्र कोऽपि क्लेशः नास्ति भवन्तः स्वेच्छया कर्तुं शक्नुवन्ति इदमेव इति नास्ति दोषः अस्ति वा अत्र शक्तिशालिनं पतिं प्राप्तुम् अभिभूता सती एकं मूषकमेव सर्वाधिकशक्तिसम्पन्नमिति मत्वा तेन विवाहं कर्तुम् इच्छां प्रकटितवती सम्यक् सम्यक् भवति तत् सरलमेव अस्ति इच्छां प्रकटितवती एवं कर्तुं शक्नुवन्ति अस्तु अग्रे सरामः सा देवी तां लिखितवती सा देवी ताम् इति अस्ति वा तां पुनः मूषिकात्वेन नाम अभिभूता एका देवी एव मूषिका ताम् इति अहं सर्वाङ्गसुन्दरीं ताम्
इति इदानीं प्रथमं रूपं गर्दभः, द्वितीयं रूपं सर्वाङ्गसुन्दरी, तृतीयं रूपम् इति कृत्वा, परन्तु तम् इत्यपि शक्यते तत्र अन्वयं कृत्वा मूषिकां, मूषकः, मूषिका पुंलिङ्गे स्त्रीलिङ्गे। हाँ, झटिति लिखन्तु, परिष्कृत्य लिखन्तु। लघुवाक्यमस्ति, भवन्तः साहसालोमन इत्यस्य विवेकपूर्ण न्यायस्य वार्तां श्रुतं भवन्तः अपि स्मरिष्यन्ति। एवं लिखितम् अस्मासु केनचित्, चिन्ता नास्ति, चिंता नास्ति। तस्य इदानीं हिंदी में समझना है पहले। आप लोग सहसालोमन के विवेकपूर्ण न्याय को सुन चुके हैं, वहां पर ये है, सुन चुके हैं, अभी स्मृति उसको आपको याद भी होगा, ऐसे ही वाक्य है, आपको यह स्मरण होगा, ऐसे करके है। उसका ही इदं रूपम, तस्यैव इदं रूपम अत्र। बहु कालं यावत् विचिन्त्य विचिन्त्य यः रात्रौ कृतवान्, तत्र वाक्यानि तथा सन्ति खलु, भवताम् अस्माकं सर्वेषां संगृह्य। कः वदति? इदानीं हिंदी भाषायां भावम् अहम् उक्तवान्, सुन चुके हैं, इसको आप कैसे भी लिख सकते हैं, मतलब आप लोग सहसालोमन के विवेकपूर्ण न्याय को सुन चुके हैं और वह याद भी होगा, आप लोग को वह याद होगा। ऐसे हाँ हाँ, सहसालोमनस्य विवेकपूर्ण न्याय वार्ता श्रुतवन्तः। हाँ, पुनः सहसोमलम से इस विवेकपूर्ण भवन एक बार न्यायस्य वार्तां, हाँ, न्यायस्य वार्तां श्रुतवन्तः। हाँ, भवन्तः अपि किञ्चित् सम्बन्धः स्यात्। स्मरणं कृतं। इदानीम् अस्तु, सम्यगेव उपविश। इदानीं बहवः एवमपि लिखन्ति, तत् ध्यानं विवेकपूर्ण न्यायस्य, बहुत देखे ऐसा, एकं समस्तं पदमस्ति, विवेकपूर्ण न्यायः इति अस्ति शब्दः, शब्दस्य प्रथमा विभक्तिरूपं। बहवः एवम् अस्मासु वयं लिखामः, विवेकपूर्ण अलग अनन्तरं न्यायस्य इति। तादृश सन्दर्भेषु अवश्यं बहवः नाम अस्माभिः अवधेयमस्ति। अस्तु, समयोपि अल्पः अस्ति। भवन्तः सहसालोमनः इत्यस्य विवेकपूर्णन्यायस्य विषये पूर्वं श्रुतवन्तः, अपि च तत् भवतां स्मरणे स्यात्। शक्यते? हाँ, स्मरन्ते अपि स्मरेयुः, अपि च तत् भवन्तः स्मरेयुः। करिष्यन्ते इति तत्र हिंदी पुस्तकायाम् ऐसे हो एतादृश शब्दाः बहवः भूतकालेपि ऐसे किए होंगे, ऐसे करेंगे, एतादृशाः शब्दाः बहवः सन्ति वाक्यानां, सुने होंगे। हाँ, हाँ हाँ, वदतु, किं किं भवान् वदतु वदतु। हाँ, सहसालोमनः, हाँ, अधुनापि स्मरन्ते इति, परन्तु तत्र किम् अस्ति वाक्यं,
आपके स्मरण होगा ऐसे ऐसे सामान्यतया तत् शुद्धम, परंतु तत्रस्थ आशयं स्वीकृत्य किंचित परिष्कार अपेक्षितः। अस्तु। अतः विवेकिनीं न्यायवार्तां हाँ हाँ, श्रुत्वा इति विवेकपूर्ण न्यायस्य। विवेकपूर्णं त्यक्त्वा विवेकिनीं न्यायवार्तां हाँ, शक्यते विवेकिनीं न्यायवार्ताम् एवं विवेकवतीं न्यायवार्तां, विवेकयुक्तां न्यायवार्तां, विवेकपूर्णां न्यायवार्तां शक्यते। तदेव संस्कृते शब्ददारिद्र्यं नास्ति, अतः वयं रूपाणि आनेतुं शक्नुमः। एवं हाँ। क्या वचने लिट् लकारस्य प्रयोगः ओ स्मरिष्यन्ति श्रोष्यन्ति इति भविष्यति वा? अत्र वा किमिति? सालोमन् इत्यस्य हाँ। विवेकिनीं न्यायवार्तां श्रोष्यन्ति स्मरन्त्यपि। ना, अत्र हिंदी में ऐसा नहीं है। हिंदी में आप सुन चुके हैं, अयम शब्द अस्ति। हाँ, सुन चुके हैं। पूर्व में ये भी है, पहले, मतलब आप लोग सहसा लोमन के विवेकपूर्ण न्याय को पहले सुन चुके हैं, ऐसे शब्द है। तदानीं किंचित वयं श्रोष्यन्ति इत्यादिकं कथम् आप एवं वा? हाँ, इदमपि वाक्यं बहुत सुन्दरमस्ति। अस्माकं देशस्य विषये कश्चित् लिखितवान्, सम्यक् लिखितवान्, प्रयासः उत्तमः आसीत्। मानव मस्तिष्कस्य याः शाखाः, मानव मस्तिष्क का ही शाखाएं हैं सब स्वीकृताः, सा भाषा भवतु, धर्म वा भवतु, पौराणिकता वा भवतु, दर्शनं कानूनं इत्यादि कानूनं, परंपराः, प्रारंभिक कलाः स्युः उत प्रारंभिक विज्ञानम, वहां पर क्या है और ऐसे करके बाद में दिया है विज्ञान। सर्वेषां विषयाणां अध्ययनाय भारतमेव सर्वाधिक उपयुक्त क्षेत्रम अस्ति। मस्तिष्क के बहुत सारे शाखाएं हैं, इन शाखाओं का अध्ययन के लिए सर्वोत्तम स्थान हमारा भारत ही है, ऐसा यह उद्देश्य है। बाकी का थोड़ा हिंदी में उस तरह के है। एतस्य परिश्रमः भवति, किंचित सम्यक् अन्वयेन सह लेखितुम्। अग्रे गच्छामः वा? दर्शयामि। चलति वा? अत्र परिष्कर्तुम् इच्छन्ति चेत् शाखा स्थाने मया पक्षः इति पक्षशब्दः स्वीकृतः भवितुम् अर्हति खलु। शाखा मस्तिष्कस्य इति उक्तम्, अतः पक्षः इति, अनेके पक्षाः भवन्ति इति उच्यते खलु। तत् दृष्ट्या मया एवं लिखितं, मानव मस्तिष्कस्य भाषा, धर्मः, पौराणिकता, दर्शनं, विधिः, परंपरा, प्रारंभिक कला, तत्र एवमेव अस्ति, प्रारंभिक कला, प्राथमिकं विज्ञानम् इति यं कमपि पक्षम् आत्मसात् कर्तुम् इच्छेत् तथा एतेषु प्रत्येकं विषयस्य अध्ययनाय भारतदेशे एव सर्वाधिकम् उपयुक्तं स्थानम् अस्ति। कानून इत्यस्य स्थाने विधि, हाँ, विधि स्थाने संस्कृति, शक्यते। परंपरा इति शब्दोऽपि संस्कृत शब्द एव,
अतः तस्य संस्कृते इति शक्यते परम्पराः। हाँ इत्यस्य कृते हाँ। न्यायव्यवस्था इति हाँ न्यायव्यवस्था इत्यपि भवितुमर्हति। नियमः इति पुनः व्यापकः शब्दः। नियमः व्यापकशब्दः। विधिरपि किञ्चित् व्यापकः परन्तु नियमेन सह इतोपि किञ्चित् न्यूनतां भजते। आत्मसात् कर्तुम् इति आत्मना योजितं तत्र आत्मसात् कर्तुं नाम उसको जानने के लिए पक्षम मतलब अपनाने के लिए अधिगन्तुं भवति। पक्षम अधिगन्तुम् इति सम्यक् अवगन्तुम् इतोपि सरलम् अवगन्तुं सामान्य शब्दः धातुपदम्। अस्तु समयः गच्छति। एतत् सरलम् अस्ति। इदं ध्यातव्यं यत् अस्माकं पुरतः ते सर्वे तथ्याः इति अस्ति। ते इति अस्ति, तथ्यः इति अस्ति, तत्र द्रष्टव्यम्। अवश्यं स्यात् येन माध्यमेन वयं जगतः एतत् येन केनापि लिखितं स्यात् परन्तु स एव परिष्कर्तुं प्रभवति। द्वितीयवारं न दृष्टवान् स्यात्। अत्र कार्यं पूरणीयम् एवं खलु। कार्यं झटिति प्रदेयमिति धिया सः लिखितवान् स्यात्। यदि सः स्वयं पश्यत् चेत् अवश्यं सः स्वयमेव परिष्करोति। अस्माकं तथा भवति खलु। तर्हि इदं ध्यातव्यं यत् अस्माकं पुरतः ते सर्वे तथ्याः अवश्यं स्यात् येन माध्यमेन वयं जगतः पूर्णम् ऐतिहासिकज्ञानं ज्ञातुं समर्थाः भवेम इत्यस्ति। अस्तु ज्ञानशब्देन प्रस्तोतुम् इति युज्यते वा न जाने। अधिगन्तुम् अवगन्तुं हाँ ज्ञानम् अवगन्तुं बोधे ना ये अर्थ है बोधयितुं मतलब जो इस तरह के ये हम ध्यान देना है कि हमारे पास वह सारे तत्व होना चाहिए जिससे हम विश्व का पूर्ण ऐतिहासिक ज्ञान को प्रस्तुत कर सके, सामने रखे। ऐसा अर्थ में है वह वाक्य हिंदी में। समक्षे भवति वा समक्षम् इति भवति वा? अस्माकं समक्षम् इति वा समक्षे इति वा? समक्षम् इत्येव खलु। समक्षे इति न। हाँ पूर्णम् इतिहासं बोधयितुं समर्थः वयं विश्वस्य पूर्णम् इतिहासं बोधयितुं इतिहास नहीं ऐतिहासिक ज्ञानम। इतिहास को ठीक है चलते इतिहासं बोधयितुं इतिहास ज्ञान को प्रदान करने के लिए ऐसे। हाँ व्यक्ति करते सम्यक् स्पष्टीकर्तुं। अस्तु चलति गच्छामः अग्रे। अस्माभिः अस्मिन् समग्र जगति तले एतादृशं देशम् अन्वेष्टव्यं यत्र प्रकृत्या उदारतया धनं शक्तिं सौन्दर्यं च दानं करोति वा प्रकृत्या उदारतया धनं शक्तिं सौन्दर्यं च दानं करोति वा प्रकृत्या द्विवारं जातं वा अत्र द्विवारम् अभवत्। तत् भवन्तः डिलीट कुर्वन्तु मनसि। अत्र तु न शक्यते इदानीम् अनन्तरम् अहं करिष्यामि। तर्हि निर्मितम् एतदर्थमेव कृतं येन तं दृष्ट्वा तम् इत्युक्ते तं देशं दृष्ट्वा स्वर्गस्य कल्पना साकारं भवितुम् अर्हति। तर्हि अहं भारतं निस्संशयेन वदामि इति अस्ति। किञ्चित् क्लम्जी इति उच्यते खलु आङ्ग्लभाषायां तथा अस्ति वाक्यं। तत् मूलं पश्यामश्चेदेव अस्य आशयः अधिरोहति।
जगति तले इति नास्ति, जगति तले इत्येव मया अवलोकितं। जगति तले इति शब्दः न, जगति तलम् इत्येव, तस्मिन् इति सप्तमी। जगति तले कमपि तादृशं देशम् अन्वेष्टुम् इच्छामः यत्र प्रकृतिः स्वतन्त्रतया धनं शक्तिं सौन्दर्यं च प्रददाति, अथवा प्रकृतिः तं देशम् इत्यत्र हलन्तं भवेत्, दोषः। तं देशम् एतदर्थं निर्मायात् तद्दर्शनेन स्वर्गस्य कल्पना साकारतां प्राप्नुयात्, तर्हि निस्सङ्कोचं निस्संशयं च वदामि सः भारतदेश इति। जातं? किमपि परिवर्तनं कर्तुम् इच्छन्ति? इदानीं भावः अवगतः? हिंदी तत्र पूर्ववाक्यस्य मतलब इस संसार में उस देश को यदि हम खोजेंगे, मतलब जहां पर प्रकृति स्वयं धन शक्ति सौंदर्य को देती है, अथवा प्रकृति उस देश को इसलिए बनाती है, उसके दर्शन से स्वर्ग का कल्पना भी हमारे सामने साकारता को प्राप्त कर लेता, ये अर्थ है। कल्पना साकारतां हाँ, तत्रापि एकं स्वप्नः इत्यपि, स्वप्नः साक्षात्कृतो स्यात्, साक्षात्कृतः नाम कल्पनायाः स्वप्नः इत्यपि शब्दः भवितुमर्हति, यतोहि काल्पनिकः भवति स्वप्नः। नाम भारतदेशस्य किमपि कश्चित् स्वप्नः अस्ति, भारतदेशे एवं भवति इति अस्माकं मनसि, तर्हि एतत् दर्शनेन यदुपरि शक्तिसौन्दर्यादि युक्तं देशं यदि वयं पश्यामः, तर्हि अस्माकं तादृश कल्पना स्वप्नः यः भवति सः अस्माकम् अक्ष्णोः पुरतः दृष्टिगोचरः भवति इति भवति। जातम्? अस्तु। आकारतां प्राप्नुयात् इति। हाँ, शक्यते। आकारतां सत्यं। साकारतां इंगितां मूर्तितां मूर्तित्वं। मूर्तित्वं इंगितां शब्दः, इंगि शब्दः नास्ति, अत्र नास्ति इंगित शब्दः। मम वाञ्छा तु एतावती अस्ति यत् एतासां परीक्षाणां संचालनं सबुद्धिं क्रियेत् इति अस्ति। बुद्धिपूर्वक, अच्छा बुद्धि से, बुद्धिमत्ता से, वहां पर है हिंदी में जो शब्द है बुद्धिमत्ता से, ऐसा। एतावती इति मम इच्छा एतावती अस्ति इति तथा समीचीनं वा? मम इच्छा एतावती अस्ति इति प्रयोगः, इतनी इच्छा है। हिंदी में हिंदी भाषा में अस्ति तत् बहुवारम्, इतनी इच्छा, मेरा इतनी ही इच्छा है इति बहुवारं प्रयोगः। अस्तु, ही और सी यदि होते थे चेत इयम् एव इच्छा, पूरी इतनी सी ही इच्छा है, पूरी इतनी इच्छा एतावती इच्छा। मम इच्छा तु इमेव अस्ति यत् एतासां परीक्षाणां संचालनं बुद्धिमत्तया क्रियेता। आत्मनेपदी धातु क्रियेता इति विधिलिंग लकारे, आत्मनेपदी विधिलिंग लकारे। अस्तु, न कृपया अवधानं यच्छन्तु। एकेपि वयं किञ्चित् अभ्यसामः इत्येव। एतद् वाक्यमस्ति अस्माकं, यत् हेडिंग अस्ति पुस्तकं, हमें भारत से क्या है, भारत हमें क्या से क्या सीखे? भारत से हम क्या सीखे, अस्य किं वदन्तु। भारत से हमें, भारत से क्या सीखे, क्या हम भारत से क्या सीखे। हम भारत से क्या सीखे, ये हेडिंग ग्रन्थस्य शीर्षकम् अस्ति। इदम् अस्माकं कृते प्राप्तस्य ग्रन्थस्य।
कः वदति लघुवाक्यं झटिति वदन्तु नो चेत् अहम् अग्रे न गच्छामि इदं वाक्यं भवतामेव अस्ति भारतात् वयं किं शिक्षेम सम्यक् भारतम् अस्मान् शिक्षयेत् इति शक्यते अस्मान् किं बोधयेत् तदपि भवति भवतिमर्हति एवमपि मदीया मतिः किमिति कुत्र भारते देशेन भारतेन इति वा भारतेन किं शिक्षितव्यम् इति शिक्षयितव्यम् इति एवं खलु शक्यते परन्तु तत्र व्याकरणादिविषये चिन्तनीयं यतोहि नाहं वैयाकरणः एवम् अतः भारत मया तु लघुसिद्धान्तकौमुदी अपि न पठिता अतः इदानीम् एतद् वाक्यद्वयं चलति वा भारतदेशात् वयं कां शिक्षां प्राप्नुयाम भारतात् अस्माभिः किं शिक्षितव्यम् इति अस्ति आगच्छन्तु वयम् इदानीं भवन्तं प्रकारस्यास्य इस प्रकार की और एक कथा श्रावयिष्यामि मतलब सुनाऊंगा जिससे बौद्ध धर्मानुयायी लोग जिससे है मुझे लग रहा था कि जिसे ऐसे होना चाहिए लेकिन जिससे वह उचित नहीं लग रहा था आगे वाक्य है वो उसका अनुवाद में किया हूं आगच्छन्तु वयम् इदानीं भवन्तं प्रकारस्यास्य एकाम अन्यम मतलब इसी प्रकार की एक और कथा आपको सुनाऊंगा ये अर्थ था उसका श्रावयिष्यामि येन बौद्ध धर्मानुयायी जनः मिथः वदन्ति परस्परं मिथः शब्दः परस्परं वदन्ति शृण्वन्ति च इति भवेत् तत्र दोषः तत्र लेखनदोषः सः मतिदोषः इति नास्ति लेखनदोषः नाम परन्तु तत्तु पत्रे तु तथैव लिखितमस्ति अतः अहं तदेव स्वीकृतवान् येन इति तत्र तथैव अस्ति इति कृत्वा कृतं परन्तु येन इति न स्यात् यत् बौद्धानुयायिनः जनाः परस्परं कथयन्ति शृण्वन्ति च इति स्यात् शक्यते परिवर्तयितुम् इच्छन्ति भवतां भवदधीनाः वयं गच्छामः समयः जायमानः अस्ति अस्तु किञ्चित् झटिति पश्यन्तु चतुर्थशताब्देः मयापि एवमेव लिखितम् आसीत् चतुर्थ्यां शताब्द्याम् इति लिखितं तदा अस्माकं कृतेपि बेङ्गलूरुनगर गमनात् पूर्वमेव इदानीं तु अत्र आगमनात् परं कार्यं दत्तम् अस्मभ्यं तु तत्र गमनात् पूर्वमेव पुटत्रयम् अनूद्य प्रेषयन्तु इति लिखितम् आसीत् तदस्माभिः कृत्वा प्रेषितं तत्र ममापि दोषः आसीत् शताब्द्याम् इति लिखितवान् परन्तु तैरुक्तं शताब्दः इत्येव शताब्दी इति नास्ति अब्दः इति शब्दः अद्यत्वे जनाः तमेव ईशायाः चतुर्थशताब्देः ग्रन्थं स्वीकुर्वन्ति इति अस्ति तस्य अनुवादः अद्यत्वे जनाः तमेव ईशवीय चतुर्थशताब्दस्य ग्रन्थः इति स्वीकुर्वन्ति पश्यन्तु ग्रन्थं स्वीकुर्वन्ति इति अस्ति ग्रन्थः इति स्वीकुर्वन्ति इति यदि तथा लेखितुम् इच्छामश्चेत् अस्तु अद्यत्वे जनाः तमेव नाम उसी ग्रंथ को ईसवी चतुर्थ शताब्द का ग्रंथ ऐसा स्वीकार करते हैं
तस्य प्रयोगं शक्यते वा? किमिति अद्यत्वे जनाः तस्य ग्रन्थस्य हाँ कालम् इति कृत्वा चतुर्थमिति हम्म। तदातमिति स्वीकुर्वन्ति। हाँ तस्य ग्रन्थस्य चतुर्थशताब्दः इति कालं स्वीकुर्वन्ति। हाँ शक्यते कालं चतुर्थशताब्दः कालमिति चतुर्थशताब्दः इति कालं स्वीकुर्वन्ति इति प्रायः न भवति कालं स्वीकुर्वन्ति इति न भवति अद्यत्वे जनाः तस्य ग्रन्थस्य कालं हाँ अब्दः इति स्वीकुर्वन्ति। एवम् एवमेव कालम् अस्तु अग्रे बौद्ध सम्राटैः किं भवेत् अत्र सम्राट्भिः इति स्यात् तृतीया बहुवचने सम्राट्भिः विनिर्मितम् अग्रे बहुवचनमस्ति अत्र तु एकवचनमस्ति विनिर्मितानां विहाराणां विद्यालयानां च उत्खनित्वा षष्ठी प्रयोगं कृत्वा क्वा प्रत्यय कथं तदानीं द्वितीया आगच्छेत् एवं खलु तेषां तत्र वस्तु कलानाम् उपरि प्रकाशः दातव्यः नाम बौद्ध परंपरा के जो बौद्ध विहार जो कहते हैं वो विद्यालय को पृथ्वी से उत्खनन करके उनको उनमें जो है वस्तुकलाएं हैं उनको उनके ऊपर प्रकाश डाले ऐसे करके वह वाक्य है तो इसका मम अनुवादः अस्ति एवं बौद्ध सम्राट्भिः विनिर्मितानां विहाराणां विद्यालयानां च उत्खननं कृत्वा तेषां वस्तुकलासु दृष्टिं कुर्युः शक्यते तेषामिति बौद्धानां तेषामिति तत्र विहारविद्यालयानां च उत्खननं कृत्वा तेषां वस्तुकलासु इति हाँ बौद्धानाम् एवम् एवम् एवं शक्यते तत्र क्रियते चेत् वस्तुकलासु इत्येव तासु विद्या वस्तुकलासु दृष्टिं कुर्युः। हाँ समीचीनं तदपि वस्तुतः प्रकाशितव्याः। हाँ वस्तुकलाः तत्रस्थाः वस्तुकलाः प्रकाशितव्याः हाँ एवं खलु सम्यक् तत्र पश्यन्तु कथं भवन्तः वदन्ति इदानीं सम्यक् वदन्ति परन्तु सर्वे न वदन्ति इति क्लेशः किमपि वक्तव्यम् अबद्धं वा सुबद्धं वा कुन्तीपुत्रो विनायकः अस्माकं कक्षायाम् आसीत् यत्किमपि पृच्छतु अहमिति किमपि वदति परन्तु तदर्थं किमस्ति सः धैर्यम् अपेक्षते खलु धैर्यं नाम सः उत्साहः दोषः अस्ति चेत् चिन्ता नास्ति वर्तमानकाले पौराणिकाः कथाः वैज्ञानिक अध्ययनस्य नीव हिंदी में है नीवं यद्यपि पूर्वमेव अभवत् पुनः अपि तस्मात् अधुना अत्यन्तं शेषम् अस्ति किमपि अस्ति तत्र वर्तमानकाले पौराणिककथाः वैज्ञानिकाध्ययनस्य आधारः यद्यपि पूर्वमेव अभवन् तथापि अधुना ततः बहु कार्यम् अवशिष्टम् अस्ति शक्यते आधाराः अभवन् इति स्यात् एकवचने क्रियते चेत् एवं न शक्यते वा अत्रैव बहु संशयः भवति बहूनां भवति अयं संशयः मम तु एवं भाति आधारः इति नाम मूल कथाः आधारः भवति यथा स्रोतः आधारः नाम आधारशिला भवन्ति यथा तथा शक्यते वा न बहु किञ्चित् मूलमपि यत्र एतादृश संशयः भवति तत्र किमपि संयोज्य वाक्यस्य निर्माणं करणीयं येन संशयः न स्यात् सः उक्तवान् तदपि तत्र दोषः नास्ति भवता उत्तमेव उक्तं सुवेदी तेन परन्तु इदमपि वाक्यं शक्यते इति मम अभिप्रायः प्रायशः उद्देश्यविधेयोः समानविभक्तिकत्वेन समानवचनत्वेन एवं वा
ये तो मया तु तत्र एवं स्रोतः इत्यादि स्थलेषु एकवचनमपि तादृशवाक्यानि दृष्टानि। अस्तु। एकमेव अस्ति हम्म। तत्र श्रोतः इत्युक्ते श्रोतानां मूलश्रोतः भूमि नाम तत् आधारः इत्यस्मिन् अर्थे कारणम् एकमेव अस्ति कारण अनेकानि सन्ति इत्यतः मूलश्रोतः इति एकं वक्तुं शक्यते। तादृशेव अर्थः खलु अत्रापि मम अभिप्रायः। अस्तु शक्यते तत्र संशय मूलाधाराः इति आधाराः इत्यपि लिखन्ति चेत् पुनः संशयो न भवति। अस्तु अग्रे तथा च अयमस्ति यत् भारतवर्षस्य दण्डस्य अयम् इतिहासः यूनान् देशस्य दण्डात् पृथक् वर्तते इति अस्ति। तथा च परिहासस्य पश्यन्तु अत्र अर्थभेदः भवति। तत्र मजा के बात है ऐसा लिखा हुआ है, मजा के बात है ऐसे। यदि आनन्दस्य विषयः इति वयम् आनन्द शब्दं स्वीकृत्य यदि तत्र वाक्यं पूरयामः तर्हि अर्थ विपरीतता आयाति। तत्र परिहासार्थेव तत्र वाक्यमस्ति। अतः तथा च आनन्दस्य विषये इत्यत्र तथा च परिहासस्य विषयः अयमस्ति यत् भारतस्य विधिशास्त्रस्य एषः इतिहासः यूनान् देशस्य विधिशास्त्रस्य इतिहासात् अत्यन्तं भिन्नः भवेत्। एवम् अस्तु अग्रे बहूनि वाक्यानि मया सज्जीकृतानि, परन्तु थॉमस कोलाब्रुकोपि एतादृक् व्यक्तिः आसीत् यः स्वजीवनकालस्य एकं विशिष्टं भागं केवलं अत्र दीर्घः स्यात् प्रच्छा इति जातं प्राच्य विद्यानाम् अध्ययने दत्तवान्। दत्तवान् इत्यत्र पश्य दत्तवान् शब्दं सरलमस्ति इति सर्वत्र न युज्यते। दत्तवान् शक्यते, परन्तु थॉमस कालब्रुकोपि एतादृशः व्यक्तिः अत्र शक्यते वा? एतादृशः व्यक्तिः नो चेत् एवं कुर्वन्ति एतादृशः व्यक्तिविशेषः अजन्तं एतादृशः व्यक्तिविशेषः आसीत् यः स्वजीवनकालस्य एकं विशिष्टं भागं केवलं प्राच्यविद्यानाम् अध्ययने यापितवान्। मतलब उन्होंने बिताया कुछ समय को उसका अध्ययन करने के लिए, इस अर्थ में है। समीचीनम्। अत एव उक्तं खलु एतादृशः व्यक्तिः आसीत्, परन्तु एतादृशः व्यक्तिः आसीत् व्यक्ति शब्दः एतादृशः इति अनयोः कथं जनः इति एतादृशः जनः आसीत् इति भवति जनः, नो चेत् व्यक्तिविशेषः इति शक्यते। एतादृशः व्यक्तिविशेषः आसीत् मनुष्य इति तत्र कथम् इति वर्यः थॉमस वर्यः थॉमस इति जातं वा? अस्तु समापयामः। प्रश्नः शङ्का मम एकः प्रश्नः